आदिकम् समग्रनापिशेत शान्ति लोकशङ्कामिमं हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायस्तु तच्च गुह्यं चकार सः समाप्नोति सुपुण्येन तं यथा वर्णी निमन्त्रिणम् सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायं वा चतुर्दशम् अष्टमं वा समाहितः ददति पतिगिन्याति नन्नथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलं विधानायं चण्डीं जपति नित्यशः ससिद्ध सगणस्तोत गन्धर्वो जायते ध्रुवम् न चैव पाटवं तस्य भयं कपि न जायते।